कृष्णस्त्वन्यत्तमं रूपं गोपविश्रम्भणं गतः शैलोऽस्मीति ब्रुवन् भूरि बलिमादद्बृहद्वपुः तस्मै नमो व्रजजने सह चक्रेत्मनात्मने अहो पश्यत शैलोऽसौ रूपेणोऽनुग्रहं व्यधात् एषो वजानतो मर्त्यान् कामरूपे वनौकसः हन्ति ह्यस्मै नमस्यामः शर्मणे आत्मनो गवाम् इत्यत्रेगो द्विजमखं वासुदेव प्रणोदिताः यथा विधायते गोपाः सह कृष्णा व्रजं ययुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 24 अथ 25 श्रीशुक उवाच इन्द्रस्तदात्मनः पूजां विज्ञाय विहतां नृप गोपेभ्यः कृष्णनाथेभ्यो नन्दादिभ्यश्चुकोपसः गणं सांवर्तकं नाम मेघानां चान्तकारिणाम् इन्द्रः प्राचोदयत् क्रुद्धो वाक्यं चाहे समान्युत अहो श्रीमदमाहात्म्यं गोपानां काननौकसां कृष्णं मर्त्यमुपाश्रित्य ये चक्रुर्देवहेलनं यथा दृढे कर्ममये रतोभिर्नामनो निभे विद्यामान् वीक्षकीं हित्वा तितीर्षन्ति भवार्णवम् वाचालं बालिशं स्तब्धम् अज्ञं पण्डितमानिनं कृष्णं मर्त्यमुपाश्रित्य गोपा च चक्षुरप्रियम् येषां श्रियावलिप्तानां कृष्णेनाध्यायितात्मनां धुनुत् श्रीमदस्तम्भं पशून्नयत संक्षयम् अहं चैरावतं नागम् आरुह्यानुव्रजे व्रजम् मरुद्गणैर्महावीर्यैर्नन्दगोष्ठजिघांसया श्रीशुक उवाच इत्थं भगवता ज्ञप्ता मेघा निर्मुक्तबन्धनाः नन्दगोकुलमासारः पीडयामासुरोज्जसा विद्योतमानाद्विद्युद्भिः स्तनन्तः स्तनयित्नुभिः तीव्रैर्मरुद्गणैर्नुन्ना ववृषुर्जलशर्कराः स्थूणा स्थूला वर्षधारा मुञ्चस्वभ्रे स्वभीक्षणशः जलौघे प्लाव्यमानाभुर्नादृश्यत नतोन्नतम् अत्यासारातिवातेन पशवो जातवेपनाः गोपा गोप्यश्च सीताता गोविन्दं शरणं ययुः शिरः सुताश्च कायेन प्रच्छाद्यासारपीडिताः वेपमाना भगवतः पादमूलमुपाययुः कृष्ण कृष्ण महाभाग त्वन्नाथं गोकुलं प्रभो त्रातुर्मर्हसि देवान्नः कुपितादभक्तवत्सल शिलावर्षनिपातेन हन्यमानमचेतनं निरीक्ष्य भगवान् मेने कुपितेन्द्रकृतं हरिः अपर्वत्युल्बलं वर्षम् इति वातं शिलामयं स्वयागे विहते स्माभिरिन्द्रो नाशाय वर्षते तत्र प्रतिविधिं सम्यक् आत्मयोगेन साधये लोके शमानिनां मोढ्यात् धरिष्ये श्रीमदं तमः न हि सद्भावयुक्तानां सुराणामीश विस्मयः मत्तो सतां मानभङ्गः प्रशमायोपकल्पते तस्मान्मच्छरणं गोष्ठं मन्नाथं मत्परिग्रहं गोपाये स्वात्मयोगेन सोऽयं मे व्रत आहितः इत्युक्त्वैकेन हस्तेन कृत्वा गोवर्धनाचलं दधार लीलया कृष्णः
छत्राकमिव बालकाः अथाह भगवान् गोपान् हेम्बतात व्रजौकसः यथोपजोषं विशत गिरिगर्तं सगोधनाः न त्रास इह वः कार्यो मध्यस्ताद्रे निपातने वातवर्षभयेनालं तत्राणं विहितं हि वः तथा निर्विशिशुर्गर्तं कृष्णास्वसितमानसाः यथावकाशं सधनाः सव्रजाः सोपजीविनः क्षुत्रिड्व्यथां सुखापेक्षां हित्वा तैर्व्रजवासिभिः वीक्षमाणो दधावद्रें सप्ताहं नाचलत्पदात् कृष्णयोगानुभावं तं निशाम्येन्द्रोऽति विस्मितः निस्तम्भो भ्रष्टसङ्कल्पः स्वानमेघान् सन्न्यवारयत् खं व्यभ्रमुदिदादित्यं वातवर्षं च दारुणं निशाम्योपरतं गोपान् गोवर्धनधरो ब्रवीत् निर्यात त्यज तत्राशं गोपाः शस्त्रे धनार्भकाः उपारतं वातवर्षं व्यदुप्रायाश्च निम्नगाः ततस्ते निर्युर्गोपाः स्वं स्वामादाय गोधनं सकटोढोपकरणं स्त्रीबालस्थविराशने भगवानपि तं शैलं स्वस्थाने पूर्ववत् प्रभुः पश्यतां सर्वभूतानां स्थापयामास लीलया तं प्रेम वेगान्निभृता व्रजौकसो यथा समीयोः परिरम्भणादिभिः गोप्यश्च स्नेहं पूजयन्मुदा तध्यक्षताभिर्युयुजुः सदाशिषः यशोदारोहिणी नन्दो रामश्च बलिनाम्बरः कृष्णमालिङ्ग्य युयुज राशिषस्नेहकातराः दिवि देवगणः साध्याः सिद्धगन्धर्वचारणाः तुष्टुवर्मुमुचुस्तुष्टाः पुष्पवर्षाणि पार्थिव शङ्खदुन्दुभयो नेदुर्दिवि देवप्रणोदिताः जगुरगन्धर्वपतयस्तुम्बुरुप्रमुखा नृप ततोऽनुरुक्तः पशुपः परिश्रितो राजन्स गोष्ठं सबलो व्रजद्धरे तथा विधान्यस्य कृतानि गोपिका गायन्त्य एयुर्मुदिता हृदि स्पृशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पञ्चविंशोऽध्यायः अथ षड्विंशोऽध्यायः श्रीशुक उवाच एवं विधानि कर्माणि गोपाः कृष्णस्य वीक्ष्यते अतद्विर्विदः प्रचुः समभेत्य सुविस्मिताः बालकस्य यदेतानि कर्माण्यत्यद्भुतानि वै कथमर्हत्यसौ जन्म ग्राम्ये स्वात्ममजुगुप्सितम् या सप्तहायनो बालः करेणैकेन लीलया कथं बिभ्रद्गिरिवरं पुष्करं गजराडिव तोकेनामिलिताक्षेण पूतनाया महौजसः पीतः सनः सह प्राणे कालेनेव वयस्तनोः हिन्वतोधस्तयानस्य मास्यस्य चरणाबुदक् अनोपदद्विपर्यस्तं रुदतः प्रप्रदाहतम् एकहायन आसीनो ह्रियमाणो विहायसा दैत्येन यस्त्रिणावर्तम् अहन कण्ठग्रहातुरम् क्वचिद्धेयङ्गवस्तैन्ये मात्रा बद्ध उलूखले गच्छन्नर्जुनयोर्मध्ये बाहुभ्यं तावपातयत् वने साञ्चारयन् वत्सान् स रामो बालकैर्वृतः हन्तु कामं बकं दौर्भ्यां मुखतोरिमपाटयत्
वत्सेषु वत्सरूपेण प्रविशन्तं जिघांसया हत्वा न्यपातयत्तेन कपित्थानि च लीलया हत्वा रासबदैतेयं तद्वन्धूश्च बलान्वितः चक्रे तालवलं क्षेमं परिपक्वफलान्वितं प्रलम्बं घातयित्वोग्रं बलेन बलशालिना अमोचयद्व्रजपशून् गोपाश्चारण्यवह्नितः आशिवीशतमाहिन्द्रं दमित्वा विमदं ह्रदात् प्रसह्योद्वास्य यमुनां चक्रेशो निर्विशोदकां दुस्त्यज्य चानुरागोऽस्मिन् सर्वेषां नु व्रजौकसां नन्दते तनयेस्माशु तस्याप्योत्पत्तिकः कथम् क्व सप्तहायनो बालः क्व महाद्रेविधारणम् ततो नो जायते शङ्का व्रजनाथ तवात्मजे नन्द उवाच श्रूयतां मे वचो गोपा वेत्तु शङ्का च वोर्भके एनं कुमारमुद्दिश्य गर्गो मे यदुवाचः वर्णाश्रयः किल स्यासन् गृह्णतोऽनुयुगं तनुः शुक्लो रक्तस्तथा पीता इदानीं कृष्णतां गतः प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजः वासुदेव इति श्रीमान् भिज्ञः सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्मानुरूपाणि तन्याहं वेद नो जनाः एष वः श्रेय आधास्यत् गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यथ पुराणेन व्रजपते साधवो दस्युपीडिताः अराजके रक्ष्यमाणा जिज्ञुर्दस्युन् समेधिताः य एतस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः नारयोऽभिभवन्त्येतान् विष्णुपक्षानिवासुराः तस्मान्नन्दकुमारोऽयं नारायणसमो गुणैः श्रियाकेत्यानुभावेन तत्कर्मसु न विस्मयः इत्यधा मां समादिश्य गर्गे च स्वगृहं गते मन्ये नारायणस्यासं कृष्णमक्लिष्टकारिणम् इति नन्दवच श्रुत्वा गर्गगीतं व्रजौकसः दृष्टश्रुतानुभावास्ते कृष्णस्यामिततेजसः मुदितानन्दमानर्चुः कृष्णं च गतविस्मयाः देवे वर्षति यज्ञविप्लवरुषा वज्रास्मपर्शानिलेः सीदत्पालपशुस्त्रियात्मशरणं दृष्ट्वानुकम्प्युत्स्मयन् उत्पाट्येककरेण शैलमबलो लीलोच्छिलीध्रं यथा बिभ्रद्गोष्ठमपान्महेन्द्रमदभित् प्रियान्न इन्द्रो गवाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षड्विंशोऽध्यायः। अथ सप्तविंशोऽध्यायः। श्रीशुक उवाच गोवर्धने धृते शैल आसाराद्रक्षिते व्रजे गोलोकादाव्रजत्कृष्णं सुरभिः शक्र एव च विविक्त उपसंगम्य व्रीडितः कृतहेलनः पस्पर्शपादयोरेनं किरीटेनार्कवर्चसा दृष्टश्रुतानुभावोऽस्य कृष्णस्यामिततेजसः नष्टत्रिलोकेशमद इन्द्र आह कृताञ्जलिः। इन्द्र उवाच
विशुद्धसत्त्वं तव धाम शान्तं तपोमयं ध्वस्तरजस्तमस्कम् मायामयोऽयं गुढसम्प्रवाहो न वेद्यते ते ग्रहणानुबन्धः कुतो नु तद्धेत्तव ईश तत्कृता लोभादयो ये बुधलिङ्गभावाः तथापि दण्डं भगवान् बिभर्ति धर्मस्य गुप्त्ये खलने ग्रहाय पिता गुरुस्त्वं जगतामधीशो दुरत्ययः काल उपात्तदण्डः हिताय स्वेच्छा तनुभिः समीहसे मानं विधुन्वन् जगदीशमानिनाम् ये मद्विधाज्ञा जगदीशमानिन् स्वां वीक्ष्य काले भयमाशु तन्मदम् हित्वार्यमार्गं प्रभजन्त्यपस्मया इहाखलानामपि तेऽनुशासनम् स त्वं ममैश्वर्यमदप्लुतस्य कृतागसस्ते विदुषः प्रभावम् क्षन्तुं प्रभोथार्हसि मूढचेतसो मैवं पुनरभुन्मतिरेष मे सति तवावतारो यमधोक्षजेह स्वयंवराणां मुरुभारजन्मनां चमूपतिना भवाय देव भवाय युष्मच्चरणानुवर्तिनाम् नमस्तुभ्यं भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सात्वतां पतये नमः स्वच्छन्दोपात्तदेहाय विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः मयेदं भगवन् गोष्ठा नाशाय सारवायुभिः चेष्टितं विहते यज्ञे मानिनातिव्रमण्युना त्वयैषानुगृहीतोऽस्मि ध्वस्तस्तम्भोवृथोद्यमः ईश्वरं गुरुमात्मानं त्वामहं शरणं गतः। श्रीशुक उवाच एवं संकीर्तितः कृष्णो मघो न भगवान्मुमा मेघगम्भीरया वाचा प्रहसन्निदमब्रवीत्। श्रीभगवानुवाच मया ते कारिमघवन् मखभङ्गो नु गृह्णता मदनुस्मृतये नित्यं मत्तस्येन्द्रशियाभृशम् मामैश्वर्यश्रीमदान्धो दण्डपाणिं न पश्यते तं भ्रंशयामि सम्पद्भ्यो यस्य चेच्छाम्यनुग्रहम् गम्यतां शक्रभद्रं वः क्रियतां मेऽनुशासनम् स्थीयतां स्वाधिकारेषु युक्तैर्भस्तम्भवर्जिते अथाह सुरभि कृष्णम् अभिवन्द्य मनस्विनी स्वसन्तानैरुपामन्त्र्य गोपरूपिणमीश्वरम्। शूरभिरुवाच कृष्ण कृष्ण महायोगिन् विश्वात्मन् विश्वसम्भव भवता लोकनाथेन सनाथा वयमच्युत त्वं नः परमकं दैवं त्वं न इन्द्रो जगत्पते भवाय भवगो विप्र देवानां ये च साधवः इन्द्रं नस्त्वाभिषेक्ष्यामो ब्रह्मणा नोदिता वयम् अवतीर्णोऽसि विश्वात्मन् भूमिर्भारापनुत्तये। श्रीशुक उवाच एवं कृष्णमुपामन्त्र्य सुरभिः पयसात्मनः जलैराकाशगङ्गाय ऐरावतकरोद्धृते इन्द्रः सुरर्षिभिः शाकं नोदितो देवमातृभिः
अभ्यसिञ्चत् दशार्हं गोविन्द इति चाभ्यथात्। तत्रागतास्तुम्बुरुनारदादयो गन्धर्ववेद्याधरसिद्धचारणा जगुर्यसो लोकमलापहं हरे सुराङ्गना सन्ननितुर्मुदान्विताः। तं तुष्टुवुर्देवनिकायकेतवो व्यवाकिरश्चाद्भुतपुष्पवृष्टिभिः लोकाः परां निर्वृत्तिमाप्नुवंस्त्रयो गावस्तदागामनयन् पयोद्धृतान् नानारंसोघसरितो वृक्ष आसन्मधुस्रवाः अकृष्टपच्यौषधयो गिरयो बिभ्रदुन्मणीन् कृष्णेऽभिषिक्त एतानि सत्त्वानि कुरु नन्दन निर्वैराण्यभवंस्तात क्रूराण्यपि निसर्गतः इति गोकुलपतिं गोविन्दं भिषिच्य सः अनुज्ञातो ययो शक्रो वृतो देवाधिभिर्दिवम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे इन्द्रस्तुतिर्नाम सप्तविंशोऽध्यायः। अथाष्टाविंशोऽध्यायः। श्रीशुक उवाच एकादश्यां निराहारः समभर्यच्च जनार्दनम् स्नातुं नन्दस्तु कालिन्द्या द्वादश्यां जलमाविशत् तं गृहीत्वा नयद्भृत्यो वरुणस्यासुरोऽन्तिकम् अविज्ञायासुरीं वेलां प्रविष्टमुदकं निशि चक्रुसुस्तमपश्यन्तः कृष्णरामेति गोपकाः भगवांस्तदुपसृत्य पितरं वरुणाधृतं तदन्तिकं गतो राजन् स्वनामभयदो विभुः प्राप्तं वीक्ष्य ऋषिकेशं लोकपालः सपर्यया महत्या पूजयित्वाः तद्दर्शनमहोत्सवः। वरुण उवाच अद्य मे निभृतो देहो देर्वार्थोऽधिगतः प्रभो त्वत्पादभाजो भगवन् न वापुः पारमध्वनः नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र श्रूयते माया लोकसृष्टे विकल्पना अजानता मामकेन मूढेन कार्यवेदिना आनीतोऽयं तव पिता तद्भवान् क्षन्तुमर्हते ममाप्यनुग्रहं कृष्ण कर्तुमर्हस्य शेषदृक् गोविन्द नीयतामेष पिता ते पितृवत्सल। श्रीशुक उवाच एवं प्रसादितः कृष्णो भगवानीश्वरेश्वरः आदायाद्गात् स्वपितरं बन्धूनां चावहन्मुदम् नन्दस्त्वतीन्द्रियं दृष्ट्वा लोकपालमहोदयं कृष्णे च सन्नतिं तेषां ज्ञातिभ्यो विस्मितो ब्रवीत् ते त्वौत्सुक्य धियो राजन् मत्वा गोपास्तमीश्वरम् अपि नः स्वगतिं सूक्ष्मा मुपाधास्यदधीश्वरः इति स्वानं स भगवान् विज्ञायाखिलदृक्स्वयं सङ्कल्पसिद्धये तेषां कृपये तदचिन्तयत् जनो वै लोक एतस्मिन् न विद्याकामकर्मभिः उच्चवचासु गतिषु न वेद स्वां गतिं भ्रमन् इति सञ्चित्य भगवान् महाकारुणिको हरिः दर्शयामास लोकं त्वं
गोपानां तमसः परं सत्यं ज्ञानमनन्तं यत् ब्रह्मज्योतिः सनातनं यद्धि पश्यन्ति मुनयो गुणापाये समाहिताः ते तु ब्रह्मरथं नीताः मग्नः कृष्णेन चोद्धृताः ददृशुर्ब्राह्मणो लोकं यत्राक्रूरोऽध्यगात् पुरा नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानं स्वविस्मिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 28 अथैकोनत्रिंशोऽध्यायः। श्रीशुक उवाच भगवान् पिता रात्रिः शरदोत्फुल्लमल्लिका वीक्ष्य रन्तुं मनश्चक्रे योगमायामुपाश्रितः तदोडुराजः ककुभकरैर्मुखं प्राच्याविलिम्पन्नरुणेण सन्तमे स चर्षणीनामुदगाच्छुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः दृष्ट्वा कुमुत्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरम् निशाम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसा आजग्मुरन्योन्यमलक्षितोद्यमाः स यत्र कान्तो जवलोलकुण्डलाः दुहन्त्योऽभिययुः काश्चित् दोहं हित्वा समुत्सुकाः पयोधिसृत्य संयाव मनुद्वास्यापराययुः परिवेशयन्त्यस्तद्धित्वा पाययन्त्यः शिशून् पयः शुश्रूत्सन्त्यः पतिन् काश्चित् नन्त्योपास्य भोजनं लिम्पन्त्यः प्रमिजन्त्योऽन्या अञ्जन्त्यः काश्च लोचने व्यत्ययस्तवस्त्रवर्णाः काश्चित् कृष्णान्तिकं ययुः तावार्यमाणः पतिभिः पितृभिर्भातृबन्धुभिः गोविन्दाप्रहितात्मानो नान्यवर्तन्तमोहिताः अन्तर्गृहगताः काश्चित् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ता दध्युर्मीलितलोचनाः दुस्सह प्रेष्ठविरहत् तीव्रवापधुताशुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जुहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः राजोवाच कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमस्ता तासां गुणधियां कथम् श्रीशुक उवाच उक्तं पुरस्तादेतत्ते चेद्यः सिद्धिं यथा गतः द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नृप अव्ययस्य प्रमेयस्य निर्गुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहम् ऐक्यं सौहृदमेव च नित्यं हरो विदधतो यान्ति तन्मयतां हिते न चैवं विस्मयः कार्यो भवता भगवत्यजे योगेश्वरेश्वरे कृष्णे
यत् एतत् विमुच्यते तादृष्ट्वान्तिकमायाता भगवानव्रजयोषितः अवदद्वदतां श्रेष्ठ वाचा पशर्विमोहयन्। श्रीभगवानुवाच स्वागतं वो महाभागाः प्रियं किं करवाणि वः व्रजस्यानामयं कच्चित् ब्रूतागमनकारणम् व्रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियात व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमा मातरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्ते यपश्यन्तो मां कृध्वं बन्धुसाध्वसम्। दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुना नीललीलेज्जत् रूपवल्लवशोभितं तद्यातमाचिरं गोष्ठं शुश्रूषध्वं पतिं सतिः क्रन्दन्ते वत्सा बालाश्च तानपाययत दुह्यत अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगतायोपपन्नं वः प्रीयन्ते मयि जन्तवः। भर्तु शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण यः प्रजानां चानुपोषणम् दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिस्त्रीभिर्न हातव्यो लोकेप्सुभिरपातके अस्वर्ग्यमयशस्यं च फल्गुकृत्स्रं भयावहम् जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणाद्दर्शनाध्यानान् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान्। श्रीशुक उवाच इति विप्रयमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाश्चिन्ता मा पुरदुरत्ययाम्। कृत्वा मुखान्यवसुचः स्वसनेन शुष्यत् बिम्बाधराणि चरणेन भुवं लिखन्त्य आस्त्रैरुपात्तमशिभिः कुचकुङ्कुमानि तस्थुरमृजन्त्य उरुदुःखभरास्मतूष्णीं प्रेष्ठं प्रियेतरमिव प्रतिभाषमाणं कृष्णं तदर्थविनिवर्तित सर्वकामा नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् संरम्भगद्गदगिरो ब्रुवतानुरक्ताः गोप्य ऊचुः मैवं विभोर्हति भवान् गदितुं निशंसं सन्त्यज्य सर्वविषयास्तव पादमूलम् भक्ता भजस्व दुरवग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षून् यत्पत्यपत्यसुहृदा मनोवृत्तिरङ्गम् स्त्रीणां स्वधर्म इति धर्मविदा त्वयोक्तम् अस्त्वेवमेतदुपदेशपदे त्वयीशे प्रेष्ठो भवास्तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशला स्व आत्मन् मिथ्याप्रिये पतिसुधा दिभिरातिर्दे किम् तन्नः प्रसीद परमेश्वरमास्मच्छिन्द्या आशां भृतां त्वयि चिरादरविन्दनेत्र
चित्तं सुखेन भवता परितं गृहेषु यन्निर्विशत्युत्करावपि गृह्यकृत्ये पादौ पदं न चलतस्तव पादमूलात् याम कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोककलगीतजरेच्छयाग्निं नो चेद्वयं विरहजाग्न्युपयुक्तदेहा ध्यानेन याम पदयो पदवीं सखेते ह्यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्मतत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमिता बत पारयाम श्रीर्यत्पदाम्बुजरश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजोष्टम् यस्यास्त्ववीक्षणकृतेऽन्यसुरप्रयासस्तद्वद्वयं च तव पादरज प्रपन्ना यन्नः प्रसीद वृजिनार्दन तेङ्घ्रिमूलं प्राप्ता विसृज्य वसतिस्त्ववदुपासनाश त्वत्सुन्दरस्मितनिरीक्षणतीव्रकाम तप्तात्मनां पुरुषभूषणदेहि दास्यम् वीक्षालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षश्रियैकरमणं च भवामदास्य कास्त्यङ्गते कल्पदायतमूर्छितेन सम्मोहितार्यचरितान्न चले त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निधेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणाम् श्रीशुक उवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपिरात्मा रामोऽप्यरिरमत् ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासाद्विजकुन्ददीधितिर्व्यरोचतेणाङ्क इवोडुभिर्वृतः उपगीयमान उद्गायन् वनिताशतयूथपः मालां बिभ्रदवैजयन्तीं व्यचरन् मण्डयन् वनं नद्यः पुलिनमाविश्य गोपेभिर्हिमवालुकं रेमे तत्तरलानन्द कुमुदामोदवायुना ब्राहुपसारपरिरम्भकरालकोरु निवेस्तनालभननर्मनखाग्रपातैः श्वेल्यावलोकहसितैर्व्रजसुन्दरीणाम् उत्तम्भयन् रतिपतिं रमयांचकार एवं भगवतः कृष्णाल् लब्धमाना महात्मनः आत्मानं मे निरेस्त्रीणां मानिन्योऽभ्यधिकं भुवि तासां तत्सौभगमदं वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैवान्तरधीयत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नामैकोनत्रिंशोऽध्यायः। अथ 30 श्रीशुक उवाच अन्तर्हिते भगवते सहसैव व्रजाङ्गना अत्यप्यस्तमचक्षाणा करिण्य इव यूथपम् गत्यानुरागस्मितविभ्रमेक्षिते मनोरमालापविहारविभ्रमे आक्षिप्तचित्तः प्रमदा रमापतेस्तास्ता विचेष्टा जगृहुस्तदात्मिकाः गतिस्मितप्रेक्षणभाषणादिषु प्रिया प्रियस्य प्रतिरूढमूर्तयः असावहं प्रीत्यबलास्तदात्मिका न्यवेदिषु कृष्णविहारविभ्रमाः गायन्त्य उच्चैरमुमेव संहता विचिक्युरुन्मत्तकवद्वनाद्वनम् पप्रच्छुराकाशवदन्तरं बहिर्भूतेषु सन्तं पुरुषं वनस्पतीन् दृष्टो वः कच्चिदस्वस्था प्लक्षज्ञग्रोधनो मनः नन्दसूनुर्गतो हृत्वा प्रेमहासावलोकने कचित् कुरबकाशोक नागपुन्नागचम्पका रामानुजो मानिनीना मितोदर्पहरिस्मितः कच्चित् तुलसी कल्याणी गोविन्दचरणप्रिये सह त्वालीकुलैर्बिभ्रत् दृष्टस्तेति प्रियोच्युतः मालत्यर्दर्शिवः कच्चिन् मल्लिके जाथियूथिके प्रीतिं भोजनयन् यातः करस्पर्शेन माधवः चूतप्रियालपनशासनकोविदार जम्बर्कबिल्वबकुलाम्रकदम्बनीपा येऽन्ये परार्थभवकायमुनोपकूला शंसन्तु कृष्णपदवीं रहितात्मनाम्नः किं ते कृतं क्षितितपो बत केशवाङ्घ्रे स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासि आप्याङ्घ्रिसम्भव उरो क्रमविक्रमाद्वा आहो वराहवपुषः परिरम्भणेन आप्येण पन्त्युपगतः प्रिययेह गात्रे तन्वन्द्रिषां सखिसु निर्वृतिमच्युतो वः कान्ताङ्गसङ्गकुचकुङ्कुमरञ्जिताय कुन्दस्रजः कुलपतेरिह वाति गन्धः बाहुं प्रियांस उपधाय गृहेत पद्मो रामानुजस्तुलसिकालिकुलैर्मदान्धे अन्वीयमान इव वस्तरवः प्रणामम् किं वाभिनन्दति चरन् प्रणयावलोके पृच्छते मालता बाहून् प्याश्लिष्टा वनस्पते नूनं तत्करजस्पृष्टा बिभ्रत्युत्पुलकान्यहो इत्युन्मत्तवचो गोप्यः कृष्णान्वेषणकातरा लीला भगवतस्तास्ता ह्यनुचक्रुस्तदात्मिका कस्याचित् पूतनान्त्यायाः कृष्णयन्त्यप्यवत्स्तनम् तोकायित्वा रुदत्यन्या
पदाहच्छकटायतीम् दैत्यायित्वा जहाराण्याम् एका कृष्णार्भवभावनाम् रिङ्गयामास काप्याङ्घ्रे कर्षयन्ते घोषनिष्वने कृष्णरामायिते द्वैतो गोपायन्त्यश्च काश्चन वत्सायतिं हन्ति चान्या तत्रैका तु बकायतीम् आहूय दूरगायद्वत् कृष्णस्तमनुकुर्वते वेणुं क्वणन्तीं क्रीडन्ते अन्यः संसन्ति साध्विते कस्याश्चित् स्वभुजं न्यस्य चलन्त्याः परा ननु कृष्णोऽहं पश्यद्गतिं ललितामिति तन्मना मा भैष्टवातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वेकैन हस्तेन यतन्त्युक्निन्दधेम्बरम् आरुह्यैकापदाक्रम्य शिरस्याः परां नृप दुष्टा हे गच्छ जातोऽहं खलानां ननु दण्डधृक् तत्रैकोवाच हे गोपा तावाग्निं पश्यतोल्बणम् चक्षुंस्यास्वपि दध्वं वा विधास्ये क्षेममञ्जसा बद्धन्यया स्रजा काचित् तन्वे तत्र उलूखले भीता सुदृक्पिधायास्यं भेजे भीतविडम्बनम् एवं कृष्णं पृच्छमाना वृन्दावनलतास्तरून् व्यचक्षत वनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयवाद्दिभिः तैस्ते पदैस्तत्पदवीं विच्छन्त्योग्रतो बला बद्ध्वाः पदे सुपृक्तानि विलोर्क्यातः समब्रुवन् कस्याः पदानि चैतानि यातायानन्दसूनुना अंसन्यस्तप्रकोष्ठायाः करेणोः करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्न विहाय गोविन्दः प्रीतो यामनयद्रः धन्या अहो अमी आल्यो गोविन्दाङ्घ्रचरणे वः यान ब्रह्मेशो रमा देवी दधुर्मूर्धन्यघनुत्तये तस्या अमूनिनः क्षोभं कुर्वन्त्युच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्तेच्युताधरम् न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरेः खिद्यत्सुजाताङ्घ्रितलां नुनिन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधुं गोप्यः पश्यत् कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मना अत्र पशूना वचयः प्रियार्थे प्रेयसा कृताः पप्रदाक्रमणे एते पश्यतात् सकले पदे केशप्रसाधनं त्वत्र कामिन्यः कामिना कृतम् तानि चूडयता कान्तम् उपविष्टमिह ध्रुवम् रेमे तया चात्मरत आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यं स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्याश्चे चेरुर्गोप्या विचेतसः यां गोपीमनयत् कृष्णो विहायान्यः स्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपीः कामयाना
मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नयमां यत्र ते मनः एवमुक्ता प्रियामाह स्कन्ध आरुह्यतामिति ततश्चान्तर्दधे कृष्णः सावधूरन्वतप्यत हा नाथ रमण प्रेष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेषं मोहितां दुःखितां सखीं तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरत्म्यात् विस्मयं परमं ययुः ततो विषन्वनं चन्द्र ज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निववृतुः स्त्रियः तन्मनस्कास्तदालापास्तद्विचेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यो नात्मा गाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्यः कृष्णभावना समवेता जगुः कृष्णं तदा गमनकाङ्क्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम 30ोऽध्यायः। अथैकत्रिंशोऽध्यायः। गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा शाश्वतत्र हि दयति दृश्यतां देक्षु तावका स्त्वयि धृतासव स्वां विचिन्वते शरदुदाशये साधुजातसत् सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वधः विषजलाप्ययात् व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भया दृषभते वयं रक्षितामुः न खलु गोपिकानन्दनो भवा नखिलदेहना मन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सख उदेयिवान् सात्वतां कुले विरचिता भयं वृष्णिधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि धेहिनः श्रीकरग्रहम् व्रजजनार्तिहन् पीरयोषितां निजजनस्मय ध्वंसनस्मित
भज सखे भवत् किङ्करीस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचे सुनः कृन्दिरेच्छयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यते रधरसीधुना प्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदा या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति हि चलसि यद्व्रजाचारयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तले वनरुहाननं वेभ्रदावृतं घनरजस्वलं दर्शयन्मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तने वर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवे स्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानन्निकाननं त्रुटियुगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृदृशां पतिसुतान्वय भ्रातृबान्धवा न ते विलङ्घ्यते यच्युतागता गतिविदस्तव गीतमोहिताः कितवयोषितः कस्त्यजेन्निशि रहसि संविदं हृच्छयोदयं
प्रहसिताननं प्रेमवीक्षणम् बृहदुरः श्रियो वीक्ष्य धाम ते मुहुरति स्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्यलं विश्वमङ्गलम् त्यजमनाक्षनस्त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनम् यते सुजातचरणाम्बुरुहं स्तनेषु भीताः शनैः प्रियदधीमहि कर्कशेषु तेनाटवी मटसि तद्व्यथते न किंस्विद् कूर्पादिभिर्भ्रमतिधिर्भवदायुषां नः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोऽध्यायः। अथ द्वात्रिंशोऽध्यायः। श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसा तासामाविरभुच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वे साक्षान्मन्मथमन्मथः तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः उत्तस्थुरयुगपतसर्वास्तन्वः प्राणमिवागतम् काचित्कराम्बुजं शौरेर्जगृहेऽञ्जलिना मुदा काचिद्दधार तद्बाहुन् मनसे चन्दनरोषितम् काचिदञ्जलिना गृह्ण तन्वीताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात् एका भ्रिकुटिमाबध्य प्रेमसन्द्रम्भविह्वला घ्नति वैक्षत्कटाक्षेपैः सन्दष्टदशनच्छदा अपरा निमिषदृग्भ्यां जुषाणा तन्मुखाम्बुजम् आपीतमपि नातृप्यत् सन्तश्चरणं यथा तं काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगृह्यास्ते योगीवानन्दसंप्लुता सर्वास्तः केशवालोक परमोत्सवनिर्वृताः जुहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जनाः ताभिर्विधूतशोकाभिर्भगवानच्युतो वृतः व्यरोचदाधिकं तात पुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दार सुरभ्यनिलषट्पदं शरच्चन्द्रासु सन्दोह ध्वस्तदोषातमः शिवं कृष्णाया हस्ततरला चित्कोमलवालुकम् तद्दर्शनाह्लादविधूतहृद्रुज मनोरथान्तं श्रुतयो यथा ययुः
श्वेरुत्तरीये कुचकुङ्कुमाङ्किते रचिक्लिपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तरहृदि कल्पितासन चकास गोपी परिषद्गतोर्चि त्रैलोक्यलक्ष्मेकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनं साहासलीलेक्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयो संस्तुत्य ईषत्कुपिता बभाषिरे गोप्य ऊचुः भजन्तोऽनुभजन्त्येक एक एतद्विपर्ययम् नो भयाश्च भजन्त्येक एतन्नो ब्रूहि साधुभो। श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते न तत्प्रसौहृदं धर्म स्वार्थार्थं तद्धि नान्यथा भजन्त्यभजतो ये वै करुणः पितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमा भजतोऽपि न वै केचित् भजन्त्यभजतः कुतः आत्मा रामाह्याप्तकामा अकृतज्ञा गुरुद्रुहः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशामनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोज्झितलोकवेद स्वानं हि वो मय्यनुवृत्तये बला मया परोक्षं भजतातिरोहितं मा सूयितुं मार्हथ तत्प्रियं प्रिया न पारयेऽहं निरवद्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वः या मा भजन् दुर्जरगेह शृङ्खलाः संवृश्च तद्वः प्रतियातु साधुना। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम 32ोऽध्यायः। अथ 33ोऽध्यायः। श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः शुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिषः तत्रारभद गोविन्दो रासक्रीडामनुव्रतेः स्त्रीरत्नैरन्वितः प्रीतैरन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपे मण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नभस्तावत् विमानशतशङ्कुलं दिवौकसां सदाराणम् औत्सुक्या प्रहितात्मनां ततो दुन्दुभयो निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः शस्त्रीकास्तद्यशोमलम् वलयानां नुपूराणां किङ्किणीनां च योषितां सप्रियाणामभूच्छब्द स्तुमूलो रासमण्डले तत्रातेषु शुभेताभिर्भगवान् देवकीसुतः
मध्ये मणीनां हेमानां महामरकतो यथा पादन्यासैर्भुजविधुतिभिः सस्मितैर्भ्रुविलासैर्भज्जन्मध्यैश्चलत्कुचपटे कुण्डलैर्गण्डलोलैः स्विद्यन्मुख्यः कबरशनाग्रन्थयः कृष्णवध्वजो गायस्त्यस्तं तडित इवता मेघचक्रे विरेजुः उच्चैर्जगुरनित्यमाना रक्तकण्ठो रतिप्रिया कृष्णाभिरमर्षमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः उन्निन्ये पूजिता तेन प्रीयता साधु साध्वती तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात् काचित् रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं स्लथद्वलयमल्लिका तत्रैकांशगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाघ्राय हृष्टरोमाचुचुम्बः कस्याचिन्नाट्यविक्षिप्त कुण्डलित्विषमण्डितम् गण्डं गण्डे सन्दधत्या आदाताम्बूलचर्वितं नृत्यन्ती गायति काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्ताधास्तनयोः शिवं गोप्यो लब्ध्वाच्युतं कान्तं श्रियम् एकान्तवल्लभं गृहीतकण्ठ्यस्तद्दोर्भ्यां गायन्त्यस्तं विजह्रिरे कर्णोत्पलाल्लकविटङ्ककपोलघर्म वक्तश्रियो वलयनूपुरघोषवाद्ये गोप्यः समं भगवता ननृतुस्वकेशस्त्र तस्त्रजो भ्रमरगायकरासगोष्ठ्याम् एवं परिस्वङ्गकराभिमर्श स्निग्धे क्षणोत्तामविलासहासे रेमे रमेशो व्रजसुन्दरीभिर्यथार्भकस्वप्रतिबिम्बविभ्रम तदङ्गसङ्गप्रमुदा कुलेन्द्रियाः केशान् दुकूलं कुचपट्टिकां वा नाञ्जः प्रतिव्योढुमलं व्रजस्त्रे यो वेस्त्रस्तामालाभरणः कुरुद्वः कृष्णविक्रीडितं वीक्ष्य मुमुहुः खेचरस्त्रियः कामार्दितः शशाङ्कश्च सगणो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतिर्गोपयोषितः रेमे स भगवांस्ताभे रात्मा रामोऽपि लीलया तासामतिविहारेण शान्तानं वदनानि सह प्रामृजत्करुणः प्रेम्णा शन्तमेनाङ्गपाणिना गोप्यः स्फुरत्पुरटकुण्डलकुन्तलात्वेट् गण्डश्रिया सुधितः सनिरीक्षणेन मानं दधत्यऋषभस्य जगुकृतानि पुण्यानि तत्कररुहस्पर्शप्रमोदाः ताभिर्युतः शममपोहितुमङ्गसङ्ग भ्रेष्टस्रजः सकुचकुङ्कुमरञ्जितायाः
गन्धर्वपालभिरनुद्रुत आविशद्वा शान्तो गजिभिरभराडिव भिन्नसेतु सोऽम्भस्यलं युवतिभिः परिषेच्यमानः प्रेम्णेक्षितः प्रहसति भिरितस्ततोऽङ्गः वैमानिके कुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलप्रसूनगन्धा नीलजुष्टदिरक्ते चचार भृङ्गप्रमदा गणावृतो यथा मदच्युतद्विवरदः करेणुभिः एवं शशाङ्कसुविराजिता निशासः सत्यकामोऽनुरताबलागणः शिशेव आत्मन्यवरुद्धसौरतः सर्वः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद्ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितं किमभिप्राय एतं नः संशयं छिन्दि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसं तेजीयसां च दोषाय वह्ने सर्वभुजो यथा नैतत्समाचरेज्जातु मनसापि हनिस्वरः विनश्यत्याच्चरन्मोढ्यात् यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत्स्ववचो युक्तं बुद्धिस्मास्तत्समाचरेत् कुशलाचरितेनेषाम् इह स्वार्थो न विद्यते विपर्ययेण वानर्थो निरहङ्कारिणां प्रभो किमुताखिलसत्त्वानां तिर्यङ्गर्त्यदिवौकसाम् ईशितुश्चेशितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविधुताखिलकर्मबन्धा स्वैरं चरन्ति मुनयोऽपि नह्यमानास्तस्येच्छया तव पुष कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति योऽध्यक्षः क्रीडनेनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशी क्रीडा यः श्रुत्वा तत्परो भवेत् नाशूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानः स्वपार्श्वस्थान् स्वान् स्वान् दारन् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितो नुशृणुयादथ वर्णयेद्यः भक्तिं परां भगवते प्रतिलभ्यकामम् हद्रोगमास्वपहिनोत्यचिरेण धीरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडावर्णनं नाम 33 अध्यायः।
अथ चतुस्त्रिंशोऽध्यायः। श्रीशुक उवाच। एकदा देवयात्रायां गोपाला जातु कौतुकाः अनोभिरनुडुद्युक्तेः प्रययुस्तेऽम्बिकावनम्। तत्र स्नात्वा सरस्वत्यां देवं पशुपतिं विभुम् आनरचुर्हणिर्भक्त्या देवीं च नृपतेऽम्बिकाम्। गावो हिरण्यं वासांसि मधुमध्वन्नमादृताः ब्राह्मणेभ्यो ददुः सर्वे देवो नः प्रीयतामिति। ऊषुः सरस्वती तीरे जलं प्राश्य धृतव्रताः रजनीं तां महाभागा नन्दसुनन्दकादयः। कश्चिन्महानहिस्तस्मिन् विपिनेति विभुक्षितः यदृच्छया गतो नन्दं शयानमुरगोग्रसीत्। स चुक्रोसाहिनाग्रस्तः कृष्णकृष्णमहानयम् सर्पो मां ग्रसते तात प्रपन्नं परिमोचय। तस्य चाक्रन्दितं श्रुत्वा गोपालः सहसोत्थिताः ग्रस्तं च दृष्ट्वा विभ्रान्ताः सर्पं बिभ्यधुरुल्मुखे। अलातेर्दह्यमानोऽपि नामुच्चत्तमुरङ्गम। तमस्पृशत्पदाभ्येत्य भगवान् सात्वतां पतिः। स वै भगवतः श्रीमत्पादस्पर्शहताशुभः भेजे सर्पवपुर्हित्वा रूपं विद्याधरार्चितम्। तमपृच्छद्धृषिकेशः प्रणतं समुपस्थितं दीप्यमानेन वपुषा पुरुषं हेममालिनम्। को भवान् परया लक्ष्या रोचते भूतदर्शनः कथं जुगुप्सितामेतां गतिं वा प्रापितो वशः। सर्प उवाच। अहं विद्याधरः कश्चित् सुदर्शन इति श्रुतः श्रिया स्वरूपसम्पत्त्या विमानेनाचरं दिशः। ऋषीन् विरूपानङ्गिरशः प्राह संरूपदर्पितः तैरिमां प्रापितो योनिं प्रलब्धे स्वेन पाप्मना। शापो मेऽनुग्रहायैव कृतस्तैः करुणात्मभिः यदहं लोकगुरुणा पदास्पृष्टो हताशुभः। तं त्वाहं भवभीतानां प्रपन्नानां भयापहम् आपृच्छे शापनिर्मुक्तः पादस्पर्शादमीवहन्। प्रपन्नोऽस्मि महायोगिन् महापुरुषसत्पते अनुजानीह मां देव सर्वलोकेश्वरेश्वर। ब्रह्मदण्डाद्विमुक्तोऽहं सद्यस्तेऽच्युतदर्शनात् यन्नाम गृह्णन्नखिलान् श्रोत्रेणात्मानमेव च। सद्यः पुनाति किं भूयस्तस्य स्पृष्टः पदाहिते इत्यनुज्ञाप्य दाशार्हं परिक्रम्यभिवन्द्य च। सुदर्शनो दिवं यातः कृच्छ्रानन्दश्च मोचितः निशाम्य कृष्णस्य तदात्मवैभवम् व्रजौकसो विस्मितचेतसस्ततः समाप्य तस्मिन् नियमं पुनर्व्रजं निपाययुस्तत्कथयन्त आदृताः। कदाचिदथ गोविन्दो रामाश्चाभूतविक्रमः विजह्रतुर्वने रात्र्यां मध्यगोव्रजयोषिताम् उपगीयमानो ललितं
स्त्रीजनिर्बद्धसौहृदैः स्वालङ्कृतानुलिप्ताङ्गौ स्रग्विणो विरजोऽम्बरौ निशामुखं मानयन्ता उदितोडुपतारकं मल्लिकागन्धमत्ताली जुष्टं कुमुदवायुना जगतुः सर्वभूतानां मनः श्रवणमङ्गलम् तौ कल्पयन्तो युगपत् स्वरमण्डलमूर्छितम् गोप्यस्तद्गीतमाकर्ण्य मूर्छिता नाविदन् नृप संस्रदूकूलमात्मानं त्रस्तकेशस्रजं ततः एवं विक्रीडतो स्वैरं गायतो सम्प्रमवत्तवत् शङ्खचूड इति ख्यातो धनदानुचरोऽभ्यगात् तयोर्निरीक्षतो राजंस्तन्नाथं प्रमदाजनं क्रोशन्तं कालयामास दिश्युदिच्यामशङ्कितः क्रोशन्तं कृष्णरामेति विलोक्य सपरिग्रहं यथा गादस्युनाग्रस्ता भ्रातरावन्वधावताम् मां भेष्टेत्यभयारावौ शालहस्तौ तरस्विनौ आसेदतुस्तं तरसा त्वरितं गुह्यकाधमं सवीक्ष्य तावनुप्राप्तौ कालमृत्यु इवोद्विजन् विसृज्य स्त्रीजनं मूढः प्राद्रवज्जीवितेच्छया तमन्वधावत गोविन्दो यत्र यत्र स धावति जिहीर्षुस्तच्छिरो रत्नं तस्थो रक्षन् स्त्रियो बलः अविदूर इवाभेद्य शिरस्तस्य दुरात्मनः जहारमुष्टिनैवाङ्ग सह चूडामणिं विभुः शङ्खचूर्णं निहत्यैवं मणिमादाय भास्वरम् अग्रजाया ददात् प्रीत्या पश्यन्तीनां च योषिताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे शङ्खचूडवधो नाम चतुस्त्रिंशोऽध्यायः। अथ पञ्चत्रिंशोऽध्यायः। श्रीशुक उवाच गोप्यः कृष्णे वनं याते तमनुद्रुतचेतसः कृष्णलीलाः प्रगायन्त्यो निन्युर्दुःखेन वासरान् गोप्य ऊचुः वामबाहुकृतवामकपोलो वल्गितभ्रुरधरार्पितवेणुं कोमलाङ्गुलिभिराश्रितमार्गं गोप्य ईरयति यत्र मुकुन्दः व्योमयानवनिता सह सिद्धैर्विस्मितास्तदुपधार्य सलज्जाः काममार्गणसमर्पितचित्ताः कश्मलं ययुरपस्मृतनिभ्यः हन्तचित्रमबलाः शृणुतेदं हारहास उरसि स्थिरविद्युत् नन्दसूनुर्यमार्तजनानां नर्मदो यर्हि कूजितवेणुः वृन्दसो व्रजवृषा मृगगावो वेणुवाद्यहृतचेतस आरात् दन्तदष्टकवलाधृतकर्णा निद्रिता लिखितचित्रमिवासन् बर्हिणस्तबकधातुपलाशैर्बद्धमल्लपरिबर्हविडम्बः कर्हिचित् सबल आलिसगोपैर्गासमाह्वयति यत्र मुकुन्दः तर्हि भग्नगतयः सरितो वै तत्पदाम्बुजरजो निलनीतम् स्पृहयतिर्वयमिव बहुपुण्याः प्रेम वेपितभुजास्तिमितापः अनुचरे समनुवर्णितवीर्य आदिपुरुष इवाचलभूतिः वनचरो गिरितटेषु चरन्तीर्वेणुना
वयति गाः स यदा हि वनलतास्तरव आत्मनि विष्णुं व्यञ्जनत्य इव पुष्पफलाढ्याः प्रणतभारविटपा मधुधारा प्रेम हृष्टतनवः ससृजुस्मः दर्शनीयतिलको वनमालात् दिव्यगन्धतुलसीमधुमत्तैः अलिकुलैर लघुगीतमभीष्टम् आद्रियञ्जर्हि सन्धितवेणुः सरसि सारसंहंसविहङ्गास् चारुगीतहृतचेतस एत्य हरिमुपासत ते यतचित्ता हन्तमिलितदृशो धृतमौनाः सह बलः स्रगवतंसविलासः सानुसुक्षितभृतो व्रजदेव्यः हर्षयन् यर्हि वेणुरवेण जातहर्ष उपरम्भति विश्वम् महदतिक्रमणसङ्कितचेता मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवर्षत सुमनोभिश्छायया च विदधत्प्रतपत्रम् विविधगोपचरणेषु विदग्धो वेणुवाद्य उरुधा निजशिक्षा तव सुतः सति यथाधरबिम्बे दत्तवेणुरनयत्स्वरजातिः सवनस्तदुपधार्य सुरेशाः शक्क सर्वपरमेष्ठिपुरोगाः कवय आनतकन्धरचित्ताः कश्मलं ययुरनिश्चिततत्त्वाः निजपदाब्जदलैर्ध्वजवज्र नीरजाङ्कुशविचित्रललामये व्रजभुवः स्मयन् खुरतोदं वर्ष्मधुर्यगतिरीडितवेणुः व्रजति तेन वयं सविलास वीक्षणार्पितमनोभववेगाः कुजगतिं गमिता न विदामः कश्मलेन कबरं वसनं वा मणिधरः क्वचिदागणयन्गा मालयादयितगन्धतुलस्याः प्रणयेनोऽनुचरस्य कदांशे प्रक्षिपन् भुजमगायत यत्र क्वणितवेणुरववञ्चितचित्ताः कृष्णमन्वसत कृष्णगृहिण्यः गुणगणार्णमनुगत्य हरिण्यो गोपिका इव विमुक्तगृहाशाः कुन्ददामकृतकौतुकवेषो गोपगोधनवृतो यमुनायां नन्दसूनुरनघे तव वत्सो नर्मदः प्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलं मानयन्मलयजस्पर्शेन वन्दिनस्तदमुपदेवगणाये वाद्यगीतवलिभिः परिबभ्रुः वत्सलो व्रजगवां यदगध्रो वन्द्यमाचरणः पथिवृद्धे कृत्सनगोधनमुपोय्य दिनान्ते गीतवेणुरनुगेडितकीर्तिः उत्सवं समरुचापि दृशीनाम् उन्नयन् खुररजच्छुरितत्र जित्यशयेति सुहृदाशिष एष देवकी जठरभूरुडुराजः मदविघूर्णितलोचन ईशन् मानदः स्वसुहृदां वनमाली बदरपाण्डुवदनो मृदुगण्डं मण्डयन् कनककुण्डललक्ष्म्या यदुपतिर्विरदराजविहारो यामनीपतिरिवेशदिनान्ते मुदितवक्त्र उपयाति दुरन्तं मोचयन् व्रजगवां दिनतापम् श्रीशुक उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायतिः रेमिरेहसु तत्तच्चित्तास्तन्मनस्का महोदयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावनक्रीडायां गोपिकायुगलगीतं नाम 35 अथ 36 श्रीशुक उवाच अथ तर्ह्यागतो गोष्ठम् अरिष्टो वृषभासुरः महिं महाककुत्कायः कम्पयन् खुरवीक्षिताम्
रम्भमाणः खरतरं पदा च विलिखन्महे उद्यम्य पुच्छं वप्राणि विषाणग्रेण चोद्धरन् किञ्चित् किञ्चित् चक्रिमुञ्चन् मूत्रयन् स्तब्धलोचनः यस्य निर्हादितेनाङ्ग निष्ठुरेण गवां नृणाम् पतन्त्यकालतो गर्भा स्रवन्ति स्म भयेन वै निर्विशन्ति घना यस्य ककुत्यच्चलशङ्कया तं तीक्ष्णसिंहमद्वीक्ष्य गोप्यो गोपाश्च तत्र सुः पशवो दुद्रुवुर्भीता राजन् सन्त्यज्य गोकुलम् कृष्ण कृष्णेति ते सर्वे गोविन्दं शरणं ययुः भगवानपि तद्वीक्ष्य गोकुलं भयविद्रुतं मा भैष्टेति गिरास्वास्य वृषासुरमुपाह्वयत् गोपालः पशुभिर्मन्द त्रासितः किमसत्तमा बलदर्पहाहं दुष्टानां त्वद्विधानं दुरात्मनाम् इत्यास्फोट्याच्युतोरिष्टं तलशब्देन कोपयन् सख्युरंसे भुजा भोगं प्रसार्यावस्थितो हरिः सोऽप्येवं कोपितोरिष्टः खुरेणावनिमुल्लिखन् उद्यपुच्छभ्रमन्मेघः क्रुद्धः कृष्णमुपाद्रवत् अग्रण्यस्तविषाणग्रह स्तब्धाशिग्लोचनोच्युतं कटाक्षिप्याद्रवत्तूर्णम् इन्द्रमुक्तोषनिर्यथा गृहीत्वा शिङ्गयोस्तम्बा अष्टादशपदानि सह प्रत्यपोवाह भगवान् गजः प्रतिगजं यथा सोपविद्धो भगवता पुनरुत्थाय सत्वरः आपतत्स्विन्न सर्वाङ्गो निःश्वसन्क्रोधमूर्च्छितः तमापतन्तं स निगृह्य शृङ्गयो पदा समाक्रम्य निपात्य भूतले निष्पीडयामास यथार्द्रमम्बरं कृत्वा विषाणेन जगान सोपतत् अश्रेग्मन्मोत्रसक्रे समुत्सृजन् क्षिपांश्च पादा ननवस्थिते क्षण जगामकृच्छ्रं निररेतरथक्षयं पुष्पैः किरन्त हरिमीडरे सुराः एवं ककुद्मिनं हत्वा स्तूयमानः स्वजातिभिः विवेशगोष्ठं सबलो गोपीनां नयनोत्सवः अरिष्टे निहते दैत्ये कृष्णेनाभूतकर्मणा कंसायाथाह भगवान् नारदो देवदर्शनः यशोदायाः सुतां कन्यां देवक्यः कृष्णमेव च रामं चारोहिणीपुत्रं वसुदेवेन बिभ्यता न्यस्तो स्वमित्रे नन्दे वैयाभ्यां ते पुरुषा हताः निशम्य तदभोजपतिः कोपात् प्रचलितेन्द्रियः निशातमसिमादत्त वसुदेव जिघांसया निवारितो नारदेन तत्सुतो मृत्युमात्मनः ज्ञात्वा लोहमयः पाशैर्बबन्ध स भार्यया प्रतियाते तु देवर्षौ कंस आभाष्य केशिनं प्रेषयामास हन्येतां भवता रामकेशवौ ततो मुष्टिकचाणूर शलतोषकलादिकान् अमात्यान् हंस्तिपांश्चैव समाहूयाह भोजराट् भो भो निशम्यतामेतत् वीरचाणूरमुष्टिकौ नन्दव्रजे किलासाते सुतावानकदुन्दुभेः रामकृष्णो ततो मह्यं मृत्यो किल निदर्शितः भवद्भ्यामिह सम्प्राप्तो
हन्येतां मल्ललीलया मञ्चाः क्रियन्तां विविधा मल्लरङ्गपरिष्यिताः पौरा जानपदः सर्वे पश्यन्तु स्वैरसंयुगम् महामात्रत्वया भद्र रङ्गद्वारयुपनीयताम् द्विपः कुवलया पीडो जहितेन ममाहितौ आरभ्यतां धनुर्यागश्चतुर्दश्यां यथाविधि विशसन्तो पशून्मेध्यान् भूतराजाय मीढुषे इत्याज्ञाप्यार्थतन्त्रज्ञ आहूय यदुपुङ्गवम् गृहीत्वा पाणिना पाणिं ततो क्रूरमुवाचः भो भो दानपते मह्यं क्रियतां मैत्रमाद्रितः नान्यस्त्वत्तो हिततमो विद्यते भोजविष्णुषु अतस्त्वामाश्रितः सौम्य कार्यगौरवसाधनं यथेन्दो विष्णुमाश्रित्य स्वार्थमध्यगमद्विभुः गच्छ नन्दव्रजं तत्र सुतावानकदुन्दुभेः आसाते ताविहानेन रथेनानयमाचिरम् निःसृष्टः किल मे मृत्युर्देवैर्वैकुण्ठसंश्रयेः तावानय समं गोपैर्नन्दाद्यैः साभ्युपायनेः घातयिष्य इहानीतो कालकल्पेन हस्तिना यदि मुक्तो ततो मल्लैर्घातये वेद्युतोपमैः